विस्मदलाजताक्षी विश्वप्रिये विष्णुमनानुकूले त्वत्पादपद्मं मयि सन्निधत्स्व श्रियै जातश्रिजा निर्जाजश्रियम्बजो जरितृभ्यो दधातु श्रियम्बसाना अमृतत्वमायन् भवन्ति सद्यः समिधामिदद्यूने श्रिय एवैनं तच्छ्रिया मा दधाति सन्ततमृचावषट्कृत्यं सन्धत्तं सन्धीयते प्रजया पशुभिः एवं वेदा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् भूमिर्भो ौर्वरिणान्तरिक्षं महित्वा उपस्थेते देव्यदिते किमन्नादमन्नाध्याजादधे आयङ्गौः प्रश्निरक्रमे दशनन्मातरं पुनः पितरं च प्रजान् सुवः संसद्धामविराजति वाक् पतङ्गाय शिश्रिये प्रत्यस्य वहत्युभिः अस्य प्राणादपानत्यन्तश्चरति रोचना यक्ष्यन्महिषस्वः यत्वा क्रुद्धः परो वपमन्युना यदवर्त्या स्वकल्पमग्ने तत्तव पुनस्त्वद्दीपजामसि यत्ते मन्युपरो तस्य पृथिवीमनुदध्वसे आदित्या विश्वे तत्ते वावसवश्च समाभदन् मेदिनी देवी वसुन्धरास्याद्वसुधा देवी वासवी ब्रह्मवर्चसः पितृणाम् श्रोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसूदरी सदने सत्यायने सीता समुद्रवती सावित्री हनो देवी मह्यकी महोधरणी महोर्व्यतिष्ठा शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी व्यापिनी सुरसित इह वायुमती जलशयनी श्रियन्धाराजा सत्यन्धोपरिमेदिनी सोपरिधत्तङ्गाया विष्णुपत्नी महीं देवीं माधवीं माधवप्रिया लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभा धनुर्धराजै विद्महे सर्वसिद्ध्यै च धीमहि तन्नाधरा प्रचोदयात् धनुर्धराजै विद्महे सर्वसिद्ध्यै च धीमहि तन्नाधरा प्रचोदयात् शृण्वन्ति श्रोणामृतस्य गोपाम् पुण्यामस्य उपशृणोमि वाचम् महीं देवीं विष्णुपत्नीमजोर्याम् प्रतीचि मे नागं हविषा यजामः त्रेधा विष्णुर्गाय विचक्रमे महीं दिवं पृथिवीमन्तरिक्षं श्रोणैति श्रव इच्छमाना पुण्यगश्लोकं यजमानाय कृण्वती ऋणाहि कृतवती सवितराधिपत्यै पयस्वतीरन् तिरासानो अस्तु ध्रुवादिशां विष्णुपत्न्यघोराश्चेशाना सहसोजामनोता बृहस्पतिर्मातरिश्वतवायुः सन्धुवानावाता अभिनो गृणन्तु विष्टम्भो दिवधरुणः पृथिव्या
अस्येषाना जगतो विष्णुपत्नी सन्नो मित्रस्सं वरुणः सन्नो भवत्वर्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि कृतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु मा अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः सन्नो मित्रस्सं वरुणः सन्नो भवत्वर्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षति शान्ति शान्तिः तच्छञ्जरावृणीमहे रातं यज्ञाय रातं यज्ञपतये देवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषज सन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः सन्नो वातः पवतां मातरिश्वासन्नस्तपतु सूर्यः महानि सम्भवन्तु नश्चकुरात्रिः प्रतिधीयता समुषाणाभ्यच्छतु समादित्य उदेतु नः शिवा नश्यन्तमा भव सुमृडीका सरस्वती मातेभ्योमसन्दृशे क्रीडायै वास्त्वशिवास्तु मध्वास्तु मन्तो भूयास्ममावास्तु चेत्स्वाक्यवास्तु स भूयात् यस्मान् द्वेष्टियं च वयं द्वेष्मः प्रतिष्ठासे प्रतिष्ठावन्तो भूयास्मप्रतिष्ठायाच्छेत्स्वाक्य प्रतिष्ठस्य भूयास्मान् द्वेष्टियं च भयं द्वेष्मः आवातवाहि भेषजं विवातवाहि यद्रपः अगं हि विश्वभेषजो देवाना दूतैयसे वा विमौ वातौ वात आसिन्धोरापरावतः लक्षं मे अन्य आवातु परान्यो वातु यद्रपः यदतो वातते गृहे मृतस्य निधिर्हितः ततो न देहि जीवसे ततो न धेहि भेषज ततो न मह आवहवात आवातु भेषज शम्भर्मयो भृदे प्रणायोगंसितारिषदे इन्द्रस्य गृहसितं त्वा प्रपद्ये सगुस्यास्वहा सहयन्मे अस्ति तेन प्रपद्ये भुवः प्रपद्ये शुभः प्रपद्ये भूर्भुवः शुभः प्रपद्ये वायुं प्रपद्ये नार्ता देवता
प्रपद्ये स्मानमाघनम् प्रपद्ये प्रजापते ब्रह्मकोशं ब्रह्म प्रपद्ये अन्तरिक्षम् अपूर्वन्तरम् बृहदग्नय पर्वताश्च यजावादस्वस्त्या स्वस्ति मान्तया स्वस्ति मानसानि प्राणापानौ मृत्युर्मापातं प्राणापानौ मामाहाशिष्टं मयि मेधां मयि प्रजां मयि अग्निस्तेजो दधातु मयि मेधां मयि प्रजा मयीन्द्र इन्द्रियं दधातु मयि मेधा मयि प्रजा मयि सूर्य प्राजो दधातु युभिरक्तभिः परिपातमस्मानरिष्टेभिरश्विना सौभगेभिः तन्नो मित्र वरुण मा महन्तामदितिस्सिन्धु पृथिवी उदद्यौः कयानश्चित्र अभवदो ते सदा वृधः सखा कया सचिष्ठजा वृता कस्त्वा सत्यो मदानाम् मगं हिष्ठो मत्सदन्धसः चिदारुजे वसु अभीषु नः सखीनामविता चरितॄणां शतं भवा स्युतिभिः वयः सुपर्णा उपसेदुरिन्द्रं प्रियमेधादृशयो नाधमानाः अपध्वान्तवो नो हि बुद्धि चक्षुर्मुम यस्मान् निधयेव बद्धान् सन्नो देवीरभीष्टय आपो भवन्तु पीतये संयोरभिस्रवन्तु नः ईशानवार्याणाम् क्षयन्ते चर्षणीनाम् अपजामि भेषज सुमित्रा न अप औषधयः सन्तु धर्मित्रास्तस्मै भोजासुर्यस्मान् वेष्टिजं च भयम् स्माः आपोहिष्ठामजो भुवस्तान ऊर्जे दधातना महेरनाय चक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः सतेरिव मातरः तस्मा अरङ्गमामभोजस्य क्षजाय जिन्वथा पापो जनयथा च नः पृथिवी शान्ता साग्निना शान्ता सा मे शान्ता सुचकं समयतु अन्तरिक्षकं शान्तं तद्वायुना शान्तं तन्मे शान्तकं सुचकं समयतु शान्ता साधित्येन शान्ता सा मे शान्ता शुचकं शमयतु पृथिवी शान्तिरन्तरिक्षकं शान्तिर्य शान्तिर्तिषः शान्तिरवान्त
ॐ शान्ति शान्ति शान्तिः शिक्षां या आख्या श्यामः अर्णस्वराः मात्रबलं सामसन्तानः युक्तस्येक्षाध्यायः सहनौ यशः सहनौ ब्रह्मवर्चसम् अथ दशसंहिताय उपनिषदं याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधि ज्योतिषमधि विद्यमधि प्रजमध्यात्मा रामः सगृहिता इत्याचक्षते अथाधिलोक पृथिवीपूर्वरूपं यौरुत्तररूपम् आकाशसन्धिः वायः सन्धानम् इत्यधिलोकम् अथाधिज्योतिषम् अग्निः पूर्वरूपम् आदित्यमुत्तररूपम् आपसन्धिः विद्युतसन्धानम् इत्यधिज्योतिषम् अथाधिविद्यम् आचार्यः पूर्वरूपम् अन्ते वास्योत्तररूपम् विद्यासन्धिः प्रवचनकं सन्धानम् इत्यधिविद्यम् अथाधिप्रजम् पातापूर्वरूपम् पिता रूपम् प्रजासन्धिः प्रजननकं सन्धानम् इत्यधिप्रजा अथाध्यात्मा अधराहणपूर्वरूपम् उत्तराहणरुत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मा महासगंहिताः य एवमेता महासगृहिता याख्याता वेदा सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्गेण लोकेन यच्छन्दसा मृषभ विश्वरूपः छन्दोभ्योऽध्यमृतात्सम्बभूव समेन्द्रो मेधया प्रणोतो अमृतस्य देवधारण भूयास शरीरं मे विचर्षण जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवन् ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाया वहन्ति वितन्वाना कुर्वाणासीरमात्मनः वासागुंसि मम कावश्च अन्नपाने च सर्वदा ततो मे सृजमावः ओमसां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिण स्वाहा यशो जने सानि स्वाहा श्रेयानवश्च सोऽसानि स्वाहा त्वा भगप्रविशानि स्वाहा
समाभग प्रविश स्वाहा अस्मिन् सहस्रशाखे विभगाहं द्वयि मृजे स्वाहा यथा प्रवतायन्ति यथा मासा अहजर एवं मां ब्रह्मचारिणः धातरायन्तु सर्वत स्वाहा प्रतिवेशोऽसि प्रमाभाहि प्रमापद्यस्वाभुवस्वरिति वा एतास्तिस्रो व्याहृतयः आसामुहस्मैतान् चतुर्थी माहाचमस्य प्रवेदयते मह इति तद्ब्रह्मा आत्मा अङ्गान्यन्या देवताः भोरिति वा अयं लोकः भवजित्यन्तरिक्ष भवरित्यसौ लोकः महजित्यादित्याः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भव इति वायोः स्ववरित्यादित्याः मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिपुंषि महीयन्ते भूरिति वार्चः भुव इति सामानि स्ववरिति यजोगंषि महजिति ब्रह्मा ब्रह्मणा सर्वे वेदा महीयन्ते भूरिति वै प्राणः भव इत्यपानः स्ववरिति व्यानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणामहीयन्ते चतस्रश्चतुर्धा चतस्रश्चतस्रो व्याहृतयः आयो वेद वेद ब्रह्म सर्वेऽस्मै देवा बलिमा वहन्ति रज एषोऽन्तर्हृतय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृत हिरण्मयः अन्तरेण तालुके एषस्तन इवावलम्बते इन्द्रयोनिः यत्रासौ केशान्तो विवर्तते व्यपोक्ष्यशीर्षकपाले भूरित्यग्नौ प्रतितिष्ठति भुव इति वायौ भुवरित्यादित्ये मह इति ब्रह्मणे आप्नोति स्वाराज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्म सत्यात्तिब्राह्मणः प्रवक्ष्यन्नाः ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति ऋतं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च नमश्च स्वाध्याय प्रवचने च समश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय
स्वाहाय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च भजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराधीतरः तपैति तपो नित्यः पौरुषेष्टिः स्वाध्याय प्रवचने एवेति नाको मौद्गल्यः तद्धि तपः अहं वृक्षस्य रेरिव ईर्तिः पृष्ठं गिरेरिव ऊर्ध्वः पित्रो वाजिरिव स्वमृतमस्मि द्रविणागं सवर्चस मेधा अमृतो क्षिताः त्रिसङ्गोर्वेदानुवचन वेदमनुच्याचार्यन्ते वासिन मनुषास्ति सत्यं वद धर्मं चरा स्वाध्यायान्मा प्रमादः आचार्याय प्रिगन्धनमाहृत्य प्रजातन्तु माव्यवच्छेत्सीः सत्यान्न प्रमदितव्यम् धर्मान्न प्रमदितव्यम् कुशलान्न प्रमदितव्यम् भूत्यैन प्रमदितव्यम् स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यम् देवपितृकार्याभ्यान्न प्रमदितव्यम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव धान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्पाकं सुचरितानि तानि त्वयोपास्यानि न इतराणि एकेतास्मच्छ्रेयागं सा ब्राह्मणाः तेषां त्वयासनेन प्रश्वसितव्यम् श्रद्धया देयम् अश्रद्धया देयम् श्रिया देयम् श्रिया देयम् भिया देयम् संविदा देयम् अथ यदि ते कर्म विचिकित्सा वा वृत्त विचिकित्सा वा स्यात् एतत्र ब्राह्मणा सम्मर्षिणः युक्ता आयुक्ताः अलोक्षाधर्मकामाः स्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेथाः तथाभ्याख्यातेषु एतत्र ब्राह्मणा सम्मर्षिणः युक्ता युक्ताः अलोक्षाधर्मकामाः स्युः यथा ते तेषु वर्तेरन् तथा तेषु वर्तेथाः एष आदेशः एष उपदेशः एषा वेदोपनिषद् एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदुपास्य सन्नो मित्रः संवरुणः सन्न भवत्पर्यमा सन्न इन्द्रो बृहस्पतिः सन्न विष्णुरुक्रमः नमो ब्रह्मणे
नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्मावादिश कृतमवादिश सत्यमवादिश तन्मामावीत् तद्वक्तारमावीत् आवीन्मा आवीद्वक्तारम् ॐ शान्ति शान्ति शान्तिः सहनाभवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः ब्रह्मविदा प्राप्नोति परम् तदेशाभ्युक्ता सत्यम् ज्ञानमनन्तम् ब्रह्म वेदनिहितम् गुहाया परमे व्योमन् स्वाष्णते सर्वान् कामान् सह ब्रह्मणा विपश्चिदेति तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः आकाशाद्वायुः वायोरग्निः अग्निरापः अद्भ्यः पृथिवी पृथिव्या ओषधयः ओषधीभ्योऽन्नम् अन्नात् पुरुषः स वा एष पुरुषन्नरसमयः तस्येदमेव शिरः अयम् दक्षिणः पक्षः अयमुत्तरः पक्षः अयमात्मा इदम् पुच्छम् प्रतिष्ठा तदप्येष श्लोको भवति अन्नात् वै प्रजा प्रजायन्ते याकाश्च पृथिवीगिश्रुताः अथ अन्ने नैव जीवन्ति अथैनदपि यन्त्यन्ततः नगं हि भूतानाम् ज्येष्ठम् तस्मात् सर्वौषधमुच्यते सर्वं वैतेन्नमाप्नुवन्ति येन्नं ब्रह्मोपासते अन्नगं हि भूतानाम् ज्येष्ठम् तस्मात् सर्वौषधमुच्यते अन्नात् भूतानि जायन्ते जातान्यन्नेन वर्धन्ते तद्यतेति च भूतानि तस्मादन्नं तदुच्यत इति तस्माद्वाये तस्मादन्नरसमयात् अन्यान्तर आत्मा प्राणमयः येनैष पूर्ण एष पुरुषविध एव अस्य पुरुषविधताम् वयम् पुरुषविधः अस्य प्राण एव शिरः ज्ञानो दक्षिणः पक्षः अपान उत्तरः पक्षः आकाश पृथिवी पुच्छम् प्रतिष्ठा तदप्येष श्लोको भवति प्राणं देवा अनुप्राणन्ति मनुष्या पशवश्च ये प्राणो हि भूतानामायुः तस्मात्
सर्वायुषमुच्यते सर्वमेव आयुर्यन्ति प्राणं ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यत इति तस्यैष एव शरीर आत्मा यः पूर्वस्या तस्माद्वाये तस्मात् प्राणमयात् अन्यन्तर आत्मा मनोमयः तेनैष पूर्णः तवा एष पुरुषविध एव तस्य पुरुषविधता अन्वयं पुरुषविधः तस्य यजुरेव शिरः दक्षिणपक्षः सामोत्तरः पक्षः आदेश आत्मा अथर्वाङ्गिरसः पुच्छं प्रतिष्ठा तदप्येष श्लोक भवति यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् अभिभेदि कदाचनेति तस्यैष एव शरीर आत्मा पूर्वस्या तस्माद्वाये तस्मान्मनोमयात् अन्यान्तर आत्मा विज्ञानमयः येनैष पूर्णः एष पुरुषविध एव तस्य पुरुषविधता अम्बजं पुरुषविधः तस्य श्रद्धैव शिरः ऋतं दक्षिणः पक्षः सत्यमुत्तरः पक्षः योग आत्मा नः पुच्छं प्रतिष्ठा तदप्येष श्लोक भवति विज्ञानं यज्ञं तनुते कर्माणि तनुतेऽपि च विज्ञानं देवाः सर्वे ब्रह्मज्येष्ठमुपासते विज्ञानं ब्रह्म चेत् वेदा तस्माच्छेन्नः प्रमाद्यति रे पाप्मनो हित्वा सर्वान् कामान् समश्नुत इति तस्यैष एव शरीर आत्मा यः पूर्वस्या तस्माद्वाये तस्माद्विज्ञानमयात् अन्यान्तर आत्मानन्दमयः तेनैष पूर्णः एष पुरुषविध एव अस्य पुरुषविधता अम्बजं पुरुषविधः अस्य प्रियमेव शिरः मोदो दक्षिणपक्षः प्रमोद उत्तरः पक्षः आनन्द आत्मा ब्रह्मपुच्छं प्रतिष्ठा तदप्येष श्लोक भवति असन्नेव स भवति असत् ब्रह्मेति वेद चेत् अस्ते ब्रह्मेति चेत् वेदा सन्तमेनन्ततो विदुरिति तस्यैष एव शरीर आत्मा यः पूर्वस्या धातो न प्रश्नाः उत विद्वानमल्लोकं प्रेत्या कश्चन गच्छति आहो विद्वानमल्लोकं प्रेत्या कश्चित् समश्नुता स्वकामयता महस्यां प्रजायेयेति सतपोतप्यता सतपस्तप्त्वा इदकं सर्वमसृजता यदिदं किञ्च तच्छृष्ट्वा तदेवानुप्राविशते तदनुप्रविश्य सत्सत्यच्च भवत् निरुक्तं च निरुक्तं च निलयनं च
nilayanam cha vijnanam cha vijnanam cha satyam cha nrutam cha satyam abhavat yadidam kincha tat satyam itya chakshate tadapyesha shloka bhavati. బంగారు నీ తను కాంతి ప్రతి వచ్చినా